नमः पार्वतीपतये श्रीविष्णुपादसम्भूते शम्भुमूर्ध्निनिवासके द्विजानां प्रत्ययार्थञ्च कूपादस्मात् समुद्भवा स्मरणात् पापशमने पीते सुज्ञानदायिनी शम्भुमूर्ध्नि सदा भासे कूपादस्मात् समुद्भवा जगतामघनाशाय भुवनत्रयवाहिनी जाह्नवीति च विख्याते कूपादस्मात् समुद्भवा भगीरथ प्रयत्नेन संभवे भुवने ततः भागीरथीति विख्याते कूपादस्मात् समुद्भवा वंदे वाराणसी वासां वंदे पतितपावनीं वंदे त्रिपथगां गंगां वंदे त्वां कूपसंभवां तव कल्लोलपूरैश्च त्वं ग्रामं विशशोभने ब्राह्मणानां सुबोधाय मद्वाक्यं सफलं कुरु उपसंहर पूरञ्च कूपे तिष्ठ सुमंगले भूयान्मातस्तव ख्यातिः कूपस्थानोद्भवेति च सहस्रमुख संकीर्णे शतशब्दविलंबिनी मामुद्धरापदम्बोधेः नास्ति मे गतिरन्यथा एतत्स्तवञ्च यज्जिह्वा पठत शृणुते शुचिः सर्वपापविनिर्मुक्तः विष्णुलोकं स गच्छति एतद्ग्रामस्थकल्याण स्थैर्यार्थं जगदीश्वरी तवापि कूपतो येऽस्मिन् स्थैर्यं भवतु कामदे प्रतिदर्शे च तोयेऽस्मिन् विशेषाद्वृश्चिके शुभे भक्त्या ये तु प्रकुर्वन्ति स्नानं तान् पावयानघे वाराणस्यां तु विश्वेश सन्निधौ तनुमार्जनं कुर्वतां यत्फलं मातः तदत्रापि प्रयच्छनः भगीरथमनोभीष्ट सिद्धये भुवनाश्रिते ब्राह्मणानां मनःपूर्त्यै मम कूपे स्थिरा भवा शंभो भवन्नाम निरंतर अनुसंधान भाग्येन भवन्तमेव यद्येष सर्वत्र तथा अन्त्यजे अद्य पश्यत्यहो कोत्र कृतः अपराधः अस्त्वेष मन्तुः पितृयज्ञनिष्ठे गंगाप्लवो यः विहितोपचित्यै दूरात्तु तन्नामजपेन शुद्धिः न स्यात् कथं मे स्मृतिः अर्थवादः त्वन्नामनिष्ठा न हि तावती मे श्रद्धा यतः कर्मसु न प्रदग्धा त्रैशंकवं मे पशुपान्तरायः मुच्येय तस्मात् कथम् आर्तबन्धो यद्यद्यते श्राद्धविनष्टिः इष्टा कोऽहं ततः अन्यच्चरितुं समर्थः श्राद्धे वृताः पूर्वदिनोपवासाः
नान्यत्र भुञ्जीयुः इदं तु खिद्ये श्रद्धालवः श्राद्धविघातभीत्या स्वात्मोपरोधं विगणय्य धीराः यत्प्रोचुः अत्रापचितिं महान्तः तत्रोचितं यद्दयया विधेहि गंगाधरा त्वद्भजनान्तराय भीत्या गृहे कूपकृत अवगाहः जानेन तीर्थान्तरम् अद्य गंगाम् आसादयेयं कथम् आर्तबन्धो नाहं तपस्वी सगरान्ववायः जानेन जन्नुः चरति क्ववेति शंभो जटाजूटम् अपावृणुष्व इत्यभ्यर्थने नालमयं वराकः गंगाधराख्या गतिरत्र नान्या तामाश्रये संकटमोचनाये गंगाधराख्या गतिरत्र नान्या तामाश्रये संकटमोचनाये गंगाधराख्या गतिरत्र नान्या तामाश्रये संकटमोचनाये हंत प्रवाहः कथमत्र कूपे विस्फूर्जति ईशः खलु मे प्रसन्नः गंगेति गंगेति हरेति गृह्णन् आप्लावितोऽहं दयया पुरारेः कूपोत्थितोऽयं करुणाप्रवाहः गांगः चिरायात्र जनान् पुनातु गंगेति गंगेति हरेति गृह्णन् आप्लावितोऽहं दयया पुरारेः कूपोत्थितोऽयं करुणाप्रवाहः गांगः चिरायात्र जनान् पुनातु।